सर्वेभ्यः नमो नमः। संस्कृत वाङ्मय आदर्श द्वितीयो भागः वरिष्ठोपाध्याय कक्षायाः नीतिशतके कालांशे भवतां सर्वेषामपि वरिष्ठोपाध्याय कक्षाया छात्राणां स्वागतम्। प्रिय छात्राः, वर्तमाने समये नीतिश काव्यस्य पठनस्य महती आवश्यकता अस्ति। एतदेव लक्ष्यीकृत्य विभागेन भवतां पाठ्यक्रमे संस्कृत वाङ्मय पुस्तके संस्कृत वाङ्मय आदर्श द्वितीय भाग पुस्तके एतत् खण्डकाव्यं निर्धारितमस्ति, निश्चीकृतमस्ति। भवतां सर्वेषामपि अस्यां कक्षायां हार्दं स्वागतं वर्तते। वयं नीतिश्लोकान् पठामः। नीतिश्लोकानाम् अध्ययनस्य वर्तमाने समये सर्वेभ्यः बहु आवश्यकता अस्ति। यदि छात्रः बाल्यकाले एव नीतिश्लोकानाम् अध्ययनम् अभ्यासं करोति तर्हि जीवने सः कदापि अनीतिपूर्णे मार्गे न चलति। एतदेव विचार्य अत्र भवतां कृते एते श्लोकाः निर्धारिताः सन्ति। अस्तु, प्रारम्भं कुर्मः। छिन्नोऽपि रोहिततरुः रोहति तरुः, क्षीणोऽप्युपचीयते पुनश्चन्द्रः, इति विमृशन्तः सन्तः सन्तप्यते न दुःखेषु। छिन्नोऽपि रोहति तरुः, क्षीणोऽप्युपचीयते पुनश्चन्द्रः, इति विमृशन्तः सन्तः सन्तप्यन्ते न दुःखेषु। छिन्नोऽपि रोहति तरुः, क्षीणोऽप्युपचीयते पुनश्चन्द्रः, इति विमृशन्तः सन्तः सन्तप्यते न दुःखेषु। प्रसंगः: प्रस्तुते श्लोके कवि उपदिशति यत् सत्पुरुषाः सदैव दुःखरहिताः तिष्ठन्ति। ये सत्पुरुषाः भवन्ति तेषां दुःखं न भवति इति अत्र वर्णितमस्ति। पदच्छेदः: छिन्नः अपि उत्तरपूर्व संधि अस्ति। छिद् धातु तय प्रत्ययकरणेन छिन्न भवति। छिन्नः अपि उत्तरपूर्वम् अस्ति। अत्र रोहति तरुः, क्षीणः अपि क्षीणोऽपि अथवापि उत्तरपूर्वं पूर्वम् उत्तमं भवति, पश्चात् पूर्वरूपं यथा अत्र अस्ति तथैव अतोरुरप्लुतादप्लुते द्वारा पूर्वम् उत्तमं भवति, पश्चात् एङ्गपदान्त द्वारा पूर्वरूपं भवति। अपि उपचीयते अप्युपचीयते यणस्ति। पुनश्चन्द्रः सत्त्वश्चत्वम्, इति विमृशन्तः सन्तः सन्तप्यते न दुःखेषु। अन्वयः: छिन्नः अपि तरुः रोहति। छिन्नः अपि तरुः रोहति। क्षीणः अपि चन्द्रः पुनः उपचीयते। पुनः उपचीयते, इति विमृशन्तः सन्तः सन्तः दुःखेषु न सन्तप्यन्ते। अत्र हेतु लिंगम वाक्यार्थ रूपेण काव्य रूपेण वर्णितम् अस्ति। लिंगम काव्य रूपेण वर्णितम् अस्ति, अतः काव्यलिंगम अत्र अलंकारः है। व्याख्या अस्ति छिन्नः अपि अर्थात कर्तितः कृतः अपि तरु वृक्षः यस्य कर्तनं संजातं छेदनं कृतं तादृशः वृक्षः पुनः रोहति, पुनः उद्भवति। रुह जन्मनि पुनः तस्य जन्म भवति। क्षीणः क्षीणावस्थां गतः, कृशः अपि चन्द्रः चन्द्रमा, इंदुः शशि, पुनः भूयः
उपचीयते उपचयं प्राप्नोति वृद्धिं प्राप्नोति। क्षीण चंद्रमा अपि पुनः पूर्णतां प्राप्नोति। एक वारं नष्टप्रायः कर्तितः कृतः नाशं प्राप्तः प्रायः वृक्ष पुनः उद्भवति, पुनः तस्य जन्म भवति। और क्षीणावस्थां गतः चंद्रः पुनः वृद्धिं प्राप्नोति इति एवं विमृशन्तः विचारयन्तः सन्तः सज्जनाः सत्पुरुषाः दुःखेषु पीडासु कष्टेषु न संतप्यन्ते, संतप्ताः न भवन्ति, पीडिताः न भवन्ति। कृतोऽपि तरुः पुनः उद्भवति। कृष्णपक्षे क्रमेण क्षीणः अपि चन्द्रमा शुक्लपक्षे पुनः वर्धते। अयं प्रकृत्या नियमः इति विचारयन्तः सज्जनाः कष्टां दशां प्राप्य अपि ते एवं न चिन्तयन्ति कष्टमस्ति कष्टमस्ति कष्टमस्ति, सर्वदा दुःखं न जपं न कुर्वन्ति तस्य, अपि तु कष्टावस्थां प्राप्यपि एवं विचारयन्ते यत् एषः प्रकृत्याः नियमः अस्ति इति विचार्य संसारे दुःखपीडिताः न भवन्ति इति तात्पर्यम्। तेषां सत्पुरुषाणां जीवने यदि दुःखम् आगच्छति अपि तदापि ते तद्दुःखं नानुभवन्ति। ते एवं चिन्तयन्ति दुःखात् अनन्तरं सुखं, सुखादनन्तरं दुःखम्। एषः प्रकृत्याः नियमः अस्ति। ये छात्राः जीवने कदापि एकसदृशः कालः नागच्छति। भवन्तः इदानीं श्रमं कुर्वन्ति, परिश्रमं कष्टपूर्वकं पठन्ति, किन्तु यदा परीक्षायाः परिणामः आगच्छति तदा समस्तः अपि श्रमः भवद्भिः विस्मर्यते। यत् कष्टम् इदानीं भवद्भिः आप्यते तस्य कष्टस्य स्मृतिमात्रापि न भविष्यति यदा परिणामः उत्तमः आगमिष्यति। महापुरुषाणाम् एतत् लक्षणम् अस्ति यत् कष्टं प्राप्य अपि ते विचलिताः न भवन्ति। ते एवं चिन्तयन्ति एषः प्रकृत्याः नियमः अस्ति, यः श्रमं करोति तस्य फलम् उत्तमः आगच्छति एव। यद्यपि श्रमकरणे कष्टं नास्ति, किन्तु बालस्वभावः कदाचित् एतत् चिन्तयति। पुनरपि भवन्तः एतत् चिन्तयन्तु यत् भवन्तः इदानीं परिश्रम्य अपि परिश्रमं कृत्वापि कालान्तरे आनन्दं सुखं प्राप्स्यन्ति। अतः भवन्तः सज्जनवत् आचरन्तु, कदापि विचलिताः न भवन्तु। प्रकृत्याः नियमः इति विचार्य तरु त्रिधातु उप्रत्यय पर्णेन तरु इति भवति। छिद धातु तय प्रत्यय रदाभ्यां निष्ठातो न पूर्वस्य चेत् द्वारा तकारस्य नकारः भवति तकारस्यापि। क्षी धातु तय प्रत्यय क्षायो मे द्वारा अत्रापि क्षीणः क्त प्रत्यय भवति तय प्रत्यय। विमृशन्त विपसर्ग मृष धातु क्षत्रि प्रत्यय विमृशन विमृशन्तो विमृशन्तः। सन्तः अस् धातु क्षत्रि प्रत्यय एवं भवति। विटिपि पादपस्तरु इत्यमरः। वृक्षः महीरुहे शाकी विटिपि पादपैतरु। केवलं विटिपि पादपैतरु एवं नास्ति, वृक्षः महीरुहे शाखी विटिपि पादपैतरु इत्यमरः। छन्दः अस्ति अत्र आर्या। आर्या नामकं मात्रिकं छन्दः अस्ति। यस्याः पादे प्रथमे द्वादश मात्रास्तथा तृतीयेऽपि अष्टादश द्वितीये चतुर्थके पंचदशार्या। अत्र लिंगम अर्थात हेतु अर्थात कारणम काव्य रूपेण अर्थात वाक्यार्थ रूपेण वर्णितम, अतः काव्यलिंगम अलंकार अस्ति। अग्रे नेता यस्य बृहस्पतिः प्रहरणं वज्रं सुरा सैनिकाः स्वर्गो दुर्गमनुग्रह किल हरे रैरावतो वारण इत्यैश्वर्य बलान्वितोऽपि बलभेद भग्ने परै संगरे तद्योक्तं ननु दैवमेव शरणं
धिग् धिग् वृथा पौरुषम् नेता यस्य बृहस्पतिः प्रहरणम् वज्रं सुरा सैनिकाः स्वर्गो दुर्गमनुग्रह किल हरे रैरावतो वारणः इत्यैश्वर्यबलान्वितोऽपि बलभेद भग्ने परैः संगरे तद्युक्तं ननु दैवमेव शरणं धिग् धिग् वृथा पौरुषम्। प्रसंग है प्रिय छात्राः एतस्य श्लोकस्य प्रसंगे कविना दैवस्य प्राधान्यं प्रतिपादितम्। एतस्मिन् श्लोके महाकविना भर्तृहरिणा भाग्यस्य प्रधानता प्रतिपादिता अस्ति। अर्थात जीवने भाग्यम् एव प्रधानमस्ति इति एतेन श्लोकेन बहु सम्यक्तया प्रतिपादितं भर्तृहरिणा। एतस्य पदच्छेदः नेता त्रिजन्तं पदमस्ति त्रिच् प्रत्यान्त नेता नेतारो नेतारः यस्य बृहस्पति प्रहरणं वज्रं सुरा सैनिकाः स्वर्गः दुर्गम स्वर्गः उत्तरसन्धि अस्ति अत्र दुर्गम अनुग्रह किल हरेः ऐरावतः ऋतुसन्धि अस्ति अत्र वारणः इत्यैश्वर्य इति ऐश्वर्य वृद्धि संधि अस्ति ऐश्वर्य बल अन्वित बलान्वित बलेन अन्वितः तत्पुरुषादि अस्ति अन्वितः अपि उत्तरपूर्वकम् बलं भिनत्ति तच्छील बलभित् उत्पल समासे अस्ति अत्र बलभित् पदे भग्नः तय प्रत्यान्तं पदं भग्नः भञ्ज धातु तय प्रत्यय भग्नः परैः संगरे तद्युक्तं जस्त्वं ननु दैवम् एव शरणं धिक् धिक् उभयत्रापि जस्त्वम् अस्ति धिक् धन धिक् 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 धन वृथा धिक् वृथा उभयत्रापि जस्त्वसन्धि पौरुष अन्वयं कुर्मः यस्य नेता बृहस्पतिः प्रहरणं वज्रः सैनिकाः सुराः सैनिकाः सुराः स्वर्गः दुर्गम अनुग्रह किल हरे ऐरावतः वारणः इति ऐश्वर्य बलान्वितः बलभिद इति ऐश्वर्य बलान्वितः बलभिद भग्नः संगरे भग्नः संगरे परैः भग्नः तद्युक्तं ननु दैवम् एव शरणं वृथा पौरुषं धिक् धिक्। व्याख्यानं कुर्मः यस्य नाम वर्ण्यमानस्य इन्द्रस्य नेतानां नायकः पथ प्रदर्शकः बृहस्पति अर्थात देवगुरु बृहस्पति अर्थात तस्य मार्गदर्शकः साक्षात् देवगुरु अस्ति। यस्य प्रहरणम् अर्थात अस्त्रं वज्रम अस्ति कुलिशम अस्ति सामान्य अस्त्रं नास्ति। सैनिकाः अर्थात युद्धकर्तारः भटाः सुराः सन्ति देवाः सन्ति। सामान्य सैनिकाः न देवाः सैनिकाः सन्ति देवराज अस्ति देवानां राजा अस्ति। दुर्गम गुप्ति स्थानं स्वर्गे अस्ति नाकः अनुग्रह हरेः कृपा अस्ति तस्य उपरि भगवतः विष्णु साक्षात् विष्णोः कृपा अस्ति किल निश्चयेन। वारणः अर्थात हस्ती करी
गजे ऐरावते अस्ति, गजेन्द्रः इति एवं प्रकारेण ऐश्वर्य बलान्वितः अपि, ऐश्वर्येण बलेन अन्वितः अपि, ऐश्वर्य बलाभ्याम अन्वितः, ऐश्वर्यं च बलं च ऐश्वर्ये बले ताभ्याम ऐश्वर्य बलाभ्याम अन्वितः, तृतीय समासः अस्ति, ऐश्वर्य बलाभ्याम अन्वितः युक्तः अपि, ऐश्वर्य युक्तः बल युक्तः, बल संपन्नः अपि, पराक्रम वैभव युक्तः अपि, बलभित बल नामक शत्रुं भिनत्ति तच्छीलः, बल नामक राक्षसं मारितवान् आसीत्, नाशितवान् आसीत्, अतः इन्द्रस्य एकं नाम अस्ति बलभित्, बल तन्नामकस्य असुरस्य भिद इन्द्रः, संग्रे संग्रामे युद्धे समरे परै अर्थात शत्रुभिः भग्नः पराजितः। यस्य पथ प्रदर्शकः विष्णु बृहस्पति अस्ति, शस्त्रं वज्रम अस्ति, सैनिकाः देवाः, गोपनीयं रक्षा योग्यं गुप्तिस्थानं स्वर्गः, हरेः कृपा अस्ति, ऐरावत सदृशः गजे अस्ति, एवं ऐश्वर्य पुनः बल द्वारा युक्त है, बल नामक शत्रु हो यह असुरस्य यह भेदता अस्ति, बल नामक राक्षसस्य यह नाशके अस्ति इंद्रः, सह एव इंद्रः संग्रामे शत्रुभिः पराजितः, तत् अतः युक्तम उचितमेव कथितम, ननु निश्चयं निश्चित रूपेण दैवं भाग्यम एव शरणं प्रधानम, वृथा निरर्थकं पौरुषं पुरुषस्य कर्म, धिक् धिक् वारं वारं धिक्कारास्तु तिरस्कारं भवति। अत्र भाग्यमेव प्रधानं भवति इति बहुधा बहु सम्यक्तया कविना वर्णितमस्ति। यस्य देवेन्द्रस्य मार्गदर्शके देवगुरु अस्ति बृहस्पति, युद्ध साधनं वज्रमस्ति, यस्य सैनिका देवाः सन्ति, यस्य गुप्तिस्थानं स्वर्गमस्ति, स्वर्गः अस्ति, यस्य रक्षकः भगवान् विष्णुः, यस्य गजेन्द्र ऐरावत सदृशः बलशाली हस्ती अस्ति, वैभव पराक्रम युक्तः इंद्रः, संग्रामे पुनरपि शत्रुभिः पराजितः, अतः प्रोक्तमेव भाग्यमेव प्रधानं किन्तु न बलम्, यस्य भाग्यस्य प्राधान्यं भवति तत् पौरुषं, तत्र पौरुषं धिक्कारास्तु। नेता नि धातु त्रिच प्रत्यय, नृ नि धातु, नि नयने, नि अणीय प्रापणे, अणीय प्रापणे धातु त्रिच प्रत्यय, नेता नेतारु नेतारः, तत्र अशुद्धं लिखितं टङ्कितम् अस्ति। बृहतां पति बृहस्पति, बृहसां पति, तत्र षष्ठी समासे अस्ति। प्रहरणं प्रय उपसर्ग ह्रीय हरणे धातु लुट् प्रत्यय प्रहरणं, वारणः व्रीय धातु लिच् प्रत्यय ल्यु कर्णेन वारणः, इरावत मतुप ऐरावतः, नहीं मतुप नास्ति, ऐरावतः एव अस्ति। बल उपपूर्वक धातु की प्रकरणेन बलभित् भवति, उपसमासः अपि अस्ति, अत्र बलं भिनत्ति तच्छीलः, भंज धातु तय प्रत्यय भग्नः, युज धातु तय प्रत्यय, युचन युज, युक्तः युक्तम नपुंसकी, शरणं श्री धातु लुट् प्रत्यय शरणं बलभिदपि, एतत् पूर्वम् आगतं पुनः आगतम्। ऐरावतो भ्रमातङ्गैरावणाभ्रमो वल्लभाः, ऐरावतः अभ्र मातंगः, ऐरावतः अभ्रम अभ्र ब्रह्मवल्लभः इति अत्र पर्यायः, शार्दूल विक्रीडितं नामकम् अत्र छन्दः अस्ति। अंतिम पंक्ति द्वारा समर्थनम् अस्ति, अतः अर्थान्तरन्यास अलङ्कारः अस्ति, भाग्यमेव अत्र कारणमस्ति। समस्त ऐश्वर्याणि सन्ति, सर्वविध बलम् अस्ति, पुनरपि संग्रामे इन्द्रः शत्रुभिः पराजितः, एतस्य समर्थनम् अत्र कृतमस्ति, भाग्यम् एव प्रधानम्, अतः अर्थान्तरन्यासलङ्कारः अस्ति। कर्मायत्तं फलं पुंसां बुद्धिः कर्मानुसारिणी, तथापि सुधिया भाव्यं सुविचार्यैव कुर्वता,
कर्मायत्तं फलं पुंसां बुद्धिः कर्मानुसारिणी तथापि सुधिया भाव्यं सुविचार्यैव कुर्वता। अनुष्टुप् छन्दे अस्ति अत्र यथा भवतां कण्ठस्थिति तथा अनुष्टुप् छन्दः भवन्तः गातुं शक्नुवन्ति। कर्म आयत्तम, कर्म आयत्तम दीर्घ संधि अस्ति कर्मणः आयत्तम तत्र षष्ठी समासे अपि अस्ति फलं पुंसां बुद्धि कर्मानुसारेण तथापि दीर्घः सुविचारी एव वृद्धि कुर्वता। प्रसंगे अस्ति अत्र श्लोकेऽस्मिन् कविना वर्णितं यत् सर्वाणि कर्माणि बुद्धिमता जनेन सुविचार्यैव करणीयानि। किमपि कार्यम् अविचार्य न करणीयं सम्यक् विचार्य एव करणीयम् इति अत्र बहु सम्यक्तया कविना वर्णितमस्ति। अन्वयः पुंसां फलं कर्मायत्तं भवति बुद्धि कर्मानुसारिणी तथापि सुधिया सुविचारी एव कुर्वता भाव्यम्। अर्थात यद्यपि पुंसां फलं कर्मायत्तं मनुष्याणां फलं परिणामः कर्माधीनं भवति। कर्मायत्तम् इत्युक्ते कर्माधीनं यथा कर्म करोति तथा फलं यद्यपि कर्माधीनं फलं भवति। बुद्धि कर्मानुसारिणी भवति। या बुद्धि अस्ति मति अस्ति या निश्चयात्मिका मति अस्ति सा कर्मानुसारिणी कर्मणः अनुसारिणी भवति प्रारब्धाधीना भवति प्रारब्ध कर्माधीना। तथापि सुधिया बुद्धिमता जनेन सुविचार्य सम्यक् विचारं कृत्वा एव हि कुर्वता कार्यकारिणा भाव्यं भवनीयम्। सर्वं जानन्ति कि सर्वं कर्माधीनं फलं भवति बुद्धि प्रारब्ध कर्मानुसारिणी भवति पुनरपि विद्वज्जनेन विचार्य एव कर्म करणीयम् इति अत्र बहु सम्यक् वर्णितम्। अतः भवन्तः सर्वं जानन्ति सर्वं पूर्वं कृतमस्ति तस्य फलं प्राप्स्यन्ति सर्वम् अस्ति व्यवस्थितं किन्तु बहु विचार्य परिश्रमः करणीयः। यद्यपि नराणां सुख दुःखादि रूपं फलं कर्मणः अधीनमेव भवति तथापि तथा मतिरपि कर्मानुगामिनी विद्यते तथापि एवं स्थितेपि बुद्धिमता मनुष्येण विचारपूर्वकमेव कार्यं करणीयम्। कर्मायत्तं कर्म आंग यत् आयत्तं बुद्ध धातु तीन प्रत्यय बुद्धि सुष्ठुधि यस्य से सुधि तेन सुधीया अत्र बहुव्रीहि समासे अस्ति सुष्ठुधि यस्य सह सुधि भू धातुर्न प्रत्ययेन भाव्यं भवति सुविचार्य सुविचार अन्यत् सुविचार्य लेवन्तं पदमस्ति सुविचार्य णिच् मध्ये लेप् सुविचारं कृत्वा सुविचार्य सुष्ठु विचार्य कुर्वता क्री धातु शक्ति प्रत्यय कुर्वता। बुद्धिर्मनीषा धिषणाधि प्रज्ञा शेमुषी मति पर्याय सन्ति। बुद्धि मनीषा धिषणाधि प्रज्ञा शेमुषी मति अधीनो निघ्न आयत्तः इति हमारा है अनुष्टुप् छन्दे अस्ति। खल्वाटो दिवसेश्वरस्य किरणैः सन्तापितो मस्तके वाञ्छन् देशमनातपं विधिवशात् तालस्य मूलं गतः तत्राप्यस्य महाफलेन पतिता भग्नं सशब्दं शिरः
प्रायो गच्छति यत्र भाग्यरहितस्तत्रैव यान्त्यापदः खल्वाटो दिवसेश्वरस्य किरणैः संतापितो मस्तके वाञ्छन् देशमनातपं विधिवशात् कालस्य मूलं गतः तत्राप्यस्य महाफलेन पतिता भग्नं सशब्दं शिरः प्रायो गच्छति यत्र भाग्यरहितस्तत्रैव यान्त्यापदः। अत्रापि शार्दूलविक्रीडितं छन्दे अस्ति। प्रियछात्राः, एतस्य प्रसङ्गे अस्ति अत्र कविः भाग्यहीनस्य जनस्य दशां वर्णयति। अर्थात् भाग्यहीनः जनः यत् किमपि आचरति, यत् किमपि करोति, यत्र कुत्रापि गच्छति तत्र आपदः आगच्छन्ति। हिंदी भाषायां प्रसिद्धमेव वाक्यं, जहाँ जहाँ पांव पड़े संतन के हो गया बंटाधार। अर्थात केचन जना एतादृशाः भवन्ति यत् किमपि कार्यं कुर्वन्ति तस्मिन् कार्ये एव आपत्ति आगच्छति। यत्र यत्र गच्छन्ति तत्र तत्र आपदः गच्छन्ति। एतद् बहु सम्यक् अत्र वर्णितमस्ति। अत्र पदच्छेदः खल्वाटः उत्तरसन्धि अस्ति। खल्वाटः दिवसेश्वरस्य, दिवसस्य ईश्वरः दिवसेश्वरः षष्ठी समासः। दिवस ईश्वरस्य गुणसन्धिः अपि अस्ति। किरणैः संतापितः, समतापितः अनुस्वार परसवर्णः अस्ति अत्र। उत्तरसन्धि संतापितः मस्तके। वाञ्छन् देशम् अनातपं, न आतपं यस्मिन् तत् अनातपम्। अन्य बहुव्रीहि अस्ति विधिवशात्, विधेः वशें विधिवशं षष्ठी समास। और विधेः वशात् तालस्य मूलं गतः। तत्र अपि तत्रापि दीर्घः। अपि अस्य अप्यस्य यण महच्च तत्फलं महाफलं तेन महाफलेन कर्म धारयः पतता भग्नं सशब्दं शब्देन सह विद्यमानं यत् तत् सशब्दं शिरः बहुव्रीहि अस्ति अत्र। प्रायः गच्छति उत्तरसन्धि यत्र भाग्येन रहितः भाग्यरहितः तृतीय तत्पुरुषः। रहितः तत्र रहितस्तत्र सत्वसन्धि तत्र एव तत्रैव वृद्धिः यान्ति आपदः। याति यातः यान्ति आपदः। यह संधि अस्ति आपद आपदौ आपदः। एतस्य अन्वयः अस्ति खल्वाटः दिवसेश्वरस्य किरणैः मस्तके संतापितः सन्। अर्थयोजनाय अस्ति सन्। मस्तके संतापितः सन् अनातपं देशं वाञ्छन् विधिवशात् तालस्य मूलं गतः। तत्रापि अस्य महाफलेन पतता, पतता महाफलेन, तत्रापि अस्य पतता महाफलेन शिरः सशब्दं भग्नं। शिरः सशब्दं भग्नम्। एतस्य समर्थनमस्ति प्रायः यत्र भाग्यरहितः गच्छति तत्र एव आपदः यान्ति। व्याख्यानं कुर्मः। खल्वाटे इत्युक्ते केशरहितः जनः, निष्केशः जनः, लुप्तरोमशिरस्कः जनः। दिवसेश्वरस्य अर्थात् सूर्यस्य, दिवसस्य ईश्वरः कः अस्ति? सूर्यः। तो दिनेशस्य सूर्यस्य किरणैः मयूखैः रश्मिभिः मस्तके शिरसि
संतापितः पीडितः अर्थात सूर्यस्य आतपेन पीडितः सन् भयंकर ग्रीष्म काले ज्येष्ठ मासे सूर्यस्य किरणैः पीडितः सन् अनातपम छायां न आतपम अनातपम छायायुक्तं देशं न विद्यते आतप यस्मिन् सह देश अनातपः देश तं देशं वाञ्छन् तं देशं तं स्थानं तद स्थानं वाञ्छन् इच्छन् अभिलषन् विधिवशात् भाग्यवशात् दैववशात् तालस्य ताल वृक्षस्य मूलं मूलभागे नीचै अधोभागे अधस्थानं गतः संप्राप्तः बहु धूप अस्ति बहु आतपः अस्ति इति विचार्यन् छायाम् अभिलषन् सौभाग्यवशात् दैवात् तालवृक्षस्य नीचै गतः तत्र तालवृक्षस्य मूलेऽपि पतता भृंशता महाफलेन विशाल पृथुल फलेन विशाल आकारेण फलेन अस्य खलवाटस्य जनस्य शिरः मस्तकं सशब्दं फट् फट् इति ध्वनिं कुर्वन् इति शब्दसहितं भग्नं स्फटितं भग्नं संजातम् स्फुटितं फूट गया हिंदी भाषा में वदन्ति सर फूट गया शिरः स्फुटितं प्रायः निश्चयेन यत्र यद स्थानं भाग्यरहितः जनः भाग्यहीनः जनः गच्छति याति तत्तद् स्थानम् एव आपदः आपत्तयः विपत्तयः यान्ति गच्छन्ति पश्यतु एकः खलवाटः जनः सूर्यकिरणैः पीडितः भूत्वा छायायुक्त प्रदेशं तालमूलस्य तालवृक्षस्य मूलं गच्छति तत्र गतः और तत्रापि किं भवति तत्र विशाल आकारस्य फलं नीचे पतति तस्य मस्तके और एकः विस्फोटः भवति और पठत् इति शब्दसहितं विदलितं मस्तकम् अतः कविना प्रोक्तं यत् प्रायशः भाग्यहीना नराः यत्र गच्छन्ति तत्र विपत्तयोऽपि सपरिवारं समायान्ति कदाचित् एवं चिन्तयन्ति स्थान परिवर्तनेन पठनं भविष्यति एवं भविष्यति एवं भविष्यति भिन्नं भिन्नं चिन्तनं भवति छात्राणां यदि पठनं करणीयमेव कुत्रापि कर्तुं शक्यते विपरीत परिस्थितौ अपि कर्तुं शक्यते गृहे व्यवधानानि अपि भवन्ति तत्रापि कर्तुं शक्यते यदि पठनं न करिष्यन्ति तर्हि कुत्रापि गच्छन्तु अस्तु पुनः अस्ति व्याकरणं दिवशेस्य ईश्वरः दिवसेश्वरः एतत् उक्तमेव पूर्वं संतापितः समतपणिच् तय प्रत्यय संतापितः वाञ्छन् वाञ्छ धातु शत्रु प्रत्यय भंज धातु तय प्रत्यय भग्नः तं भग्नं भाग्येन रहितः उक्तं पूर्वं तृतीयपुरुषः आपद क्विप् आपदः बहुवचने रूपम् अस्ति कोशे अस्ति किरणोस्त्रमयूखांशु गभस्ति घृणिरश्मयः इति पर्यायाः सन्ति किरण किरण अस्त्रम् अस्त्र मयूख अंशु गभस्ति घृणी रश्मि रश्मयः विधिर्विधाने दैवेपि विधि विधान दैवं दैवं दिष्टं भागदेवं भागदेवं शार्दुर्विकृतं छन्दे अस्ति अंतिम वाक्येन समर्थनं कृतम् अस्ति अतः अर्थान्तरन्यासोऽलङ्कारः अस्ति अस्तु प्रिय छात्राः भवद्भ्यः सर्वेभ्यः नमो नमः वयम् अग्रिमकालांशे पुनः मिलामः तावत् सर्वेभ्यः पुनः नमो नमः।